श्री गुरुभ्यो नमः। श्री गुरुभ्यो नमः। आदिशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वंदे गुरु परंपराम्। परम पूज्यानां अस्मद्विद्यागुरूणां चरणयोः सश्रद्धं साष्टांगं प्रणिपत्य अद्यतनः शब्दरत्न सहित प्रौढ़ मनोरमा ग्रंथस्य पाठः आरभ्यते। पूर्वं प्रियत्रिशब्दे प्रियाः प्रियाः त्रयः यस्याः सा प्रियत्री। अत्र त्रिशब्दस्य स्थाने तिसरी आदेशः न भवति। तदर्थम् अन्यैः पृथक् पृथक् रूपेण व्याख्यानं कृतं। स्त्रियाम् इत्यस्य त्रिचतुरोः इत्यत्र विशेषणतया अन्वयः अथवा अंगस्य इत्यत्र विशेषणतया अन्वयः इति पक्षम् उद्भाव्य स्त्रियां त्रिचतुरोः इत्यत्रैव विशेषणतया अन्वयः इति पक्षं स्वीकृत्य समासे जहत्स्वार्था अजहत्स्वार्था इति वृत्तिद्वयं स्वीक्रियते। जहत्स्वार्था वृत्तिपक्षे तु स्त्रियाम् इत्यस्य अंगविशेषणत्वमपि संभवति। अतः स्त्रियाम् अर्थे विद्यमानांगावयवस्य त्रिशब्दस्य स्थाने तिसरी आदेशः अयमपि अर्थः भवितुम् अर्हति इति सर्वोऽपि विचारः ह्यस्तनपाठे जातः। इदानीम् अभिप्रायः कः? प्रियत्रिशब्दे यदा अन्य पदार्थः स्त्री वर्तते तदा तिसरी आदेशः न भवति। एवंच समासे कदा तिसरी आदेशः भवति कदा तिसरी आदेशः न भवति इति चेत् उच्यते यदा त्रिशब्दः स्त्रियां वर्तते, समासः नपुंसकलिंगे पुल्लिंगे वा भवति, तदा त्रिशब्दस्य स्थाने तिसरी आदेशः भवति। यदा त्रिशब्दः पुल्लिंगे वर्तते, लौकिक विग्रहवाक्ये त्रिशब्दः पुल्लिंगे वर्तते, समासार्थः स्त्रीलिंगम् अस्ति, तदा त्रिशब्दस्य स्थाने तिसरी आदेशः न भवति। त्रिशब्दः स्त्रीलिंगे वर्तते, समासार्थः नपुंसकलिंगः लिंगं वर्तते, तदा त्रिशब्दस्य स्थाने तिसरी आदेशः भवति इति निष्कर्षः वर्तते। कः निष्कर्षः? समास घटक त्रिशब्दस्य स्थाने तिसरी आदेशः कदा भविष्यति कदा न भविष्यति? त्रिशब्दः लौकिक विग्रह वाक्ये पुल्लिंगे वर्तते, समासार्थः स्त्रीलिंगम्, तदा त्रिशब्दस्य स्थाने तिसरी आदेशः न भवति। यथा प्रियाः त्रयः यस्याः सा प्रियत्री। अत्र
त्रिशब्दः पुल्लिङ्गे वर्तते, अन्यपदार्थः स्त्रीलिङ्गम् अस्ति। एवञ्च अत्र त्रिशब्दस्य स्थाने तिसरी आदेशः न भवति। अन्यपदार्थः पुल्लिङ्गं नपुंसकलिङ्गं वा, यदि लौकिक विग्रहवाक्ये त्रिशब्दः स्त्रीलिङ्गे वर्तते तदा त्रिशब्दस्य स्थाने तिसरी आदेशः भवति। प्रियाः तिस्रः ब्राह्मण्यः यस्य ब्राह्मणस्य, सः प्रियतिसा ब्राह्मणः, अत्र तिसरी आदेशः भवति। प्रियाः तिस्रः यस्य ब्राह्मणकुलस्य, तत्कुलं प्रियतिसृकुलं, प्रियतिसृकुलं, तत्कुलं प्रियतिसृकुलम्, अत्र तिस्रादेशः भवति इति अस्य मनोरमा ग्रन्थस्य सारांशः वर्तते। प्रियत्रि शब्द विषये सारांशः गृहीतः। हाँ हाँ, तदा न भविष्यति। जहत् स्वार्थावृत्ति पक्षः अंगीक्रियते खलु। जहत् स्वार्थावृत्ति पक्षे यदि प्रियाः तिस्रः यस्याः इति अस्ति, अन्य पदार्थः वर्तते स्त्रीलिङ्गं, त्रिशब्दः यदि पुल्लिङ्गतया अंगीक्रियते तदा तु अन्य पदार्थस्य स्त्रीत्वेपि तिस्रादेशो न भवति। अन्य पदार्थः स्त्रीलिङ्गं भवतु, नपुंसकलिङ्गं वा भवतु, पुल्लिङ्गं वा भवतु, यदि त्रिशब्दः लौकिक विग्रहवाक्ये स्त्रियां वर्तते तदा तिस्रादेशः भविष्यति इति गृहीतं। कदा तिस्रादेशः? भविष्यति। समासार्थः स्त्रीलिङ्गं भवतु, नपुंसकलिङ्गं भवतु, क्लीवलिङ्गं वा भवतु, तिस्रादेशस्य कृते त्रिशब्दस्य स्त्रियां वृत्तिता अपेक्षते। त्रिशब्दस्य यदि स्त्रियां वृत्तिता अस्ति तदा त्रिशब्दस्य स्थाने तिस्रादेशः भविष्यति इति अवगतम्। त्रिशब्दस्य स्थाने कदा तिस्रादेशः? अद्य इयं नागता। सर्वे नागताः सन्ति? अस्तु। त्रिशब्दस्य स्थाने कदा तिस्रादेशः? स्त्रियां वर्तते। समासार्थः नपुंसकलिङ्गः, अर्थात् अन्य पदार्थः स्त्रीलिङ्गे भवतु, नपुंसकलिङ्गे वा भवतु अथवा क्लीवलिङ्गे वा पुल्लिङ्गे वा भवतु, तावतापि त्रिशब्दस्य स्थाने तिस्रादेशः भविष्यति इति तात्पर्यं वर्तते। इति तात्पर्येण मनोरमायाम् अत्र च प्रमाणं प्रत्ययोत्तरपदयोश्च इति सूत्रस्थ भाष्य संदर्भः। एतादृश अर्थस्वीकारे सारांशस्वीकारे प्रमाणं किमस्ति चेत् प्रमाणं वर्तते प्रत्ययोत्तरपदयोश्च इति सूत्रस्थं भाष्यम्। अलौकिक विग्रहवाक्ये अस्ति न वा इति तु न ज्ञातुं शक्यते, लौकिक विग्रहवाक्ये। तर्हि अत्र प्रमाणं वर्तते प्रत्ययोत्तरपदयोश्च इति सूत्रस्थं भाष्यम्। तत्र भगवता भाष्यकृता त्रिचतुरयुष्मदस्मद्ग्रहणेषु अर्थग्रहणं शब्दविशेषणम् इति उक्तम्। त्रिचतुरयुष्मदस्मद्ग्रहणेषु अर्थग्रहणं शब्दविशेषणम्। त्रिचतुरौ स्त्रियां वर्तेते यद्यपि इति भाष्य संदर्भं वदामि, तथा भाष्यमस्ति। त्रिचतुरौ स्त्रियां
वर्त्येते। यद्यपि समासार्थः पुल्लिंगः नपुंसकलिंगो वा तदापि तिस्री आदेशः भवत्येव। त्रयः प्रियाः त्रयः प्रियाः प्रियाः त्रयः न न न यस्याः इत्युच्यमाने अत्र तिस्री आदेशः न भविष्यति। त्रयः इति पुल्लिंगे वर्तते। प्रियाः तिस्रः यस्य ब्राह्मणस्य सः प्रियतिसा प्रियतिस्रौ प्रियतिस्रः इति क्रमेण प्रियाः तिस्रः ब्राह्मण्यः यस्य ब्राह्मणस्य इति विग्रहं कृत्वा भाष्ये प्रियतिसा प्रियतिस्रौ प्रियतिस्रः। अत्र भगवता साक्षात् कंठरवेण उक्तं समासार्थः नपुंसकं भवतु पुल्लिंगो वा भवतु यदि त्रिशब्दः स्त्रियां वर्तते तदा तिस्री आदेशः भवति। अतः मनोरमाकारैः उच्यते एतादृश सारांश स्वीकारे अर्थस्वीकारे प्रत्योत्तरपदयोश्च इति सूत्रस्थः भाष्य संदर्भ एव प्रमाणं वर्तते। तर्हि त्रिशब्दस्य स्थाने वृत्तिघटक त्रिशब्दस्य स्थाने कदा तिस्रादेशः इति सम्यक्तया अवगतं सर्वैः अवगतं न वा? अवगतं खलु? तत्र च प्रत्योत्तरपदयोश्च इति सूत्रस्थः भाष्य संदर्भः प्रमाणं वर्तते इति आगतम्। एतदनन्तरं शब्दरत्नकारैः अत्रेदं तत्त्वम् इत्यादिना प्रियत्रिशब्दे जहत्स्वार्थावृत्तिः वर्तते अजहत्स्वार्थावृत्तिः नास्ति इति उक्तं खलु अत्रेदं तत्त्वम् इत्यनेन। ततः पूर्वम् अत्रेदं वक्तव्यम् इत्यादिना अजहत्स्वार्थावृत्तिपक्षे तु त्रिशब्दः स्त्रियां वर्तत एव इति कथं पुन्नपुंसकयोरेव वृत्तिता संगच्छताम् इति उक्तम्। इदानीं भट्टोजिदीक्षितस्य मतं खण्डयितुं शब्दरत्नकारैः आरभ्यते। अस्मिन् विषये भट्टोजिदीक्षितेन यः अर्थः उक्तः सः अर्थः हरिदीक्षितेभ्यः न रोचते। प्रथमः अर्थः कः? प्रियत्रिशब्दे अजहत्स्वार्थावृत्तिपक्षे त्रिशब्दः स्त्रियां वर्तत एव इति अयं प्रथमः पक्षः उपस्थापितः। एवं खलु शब्दरत्नकारैः उच्यते भट्टोजिदीक्षितस्य इदं कथनम् उचितं नास्ति। कुतः? इदानीम् अजहत्स्वार्थावृत्तिपक्षः इत्यस्य भवद्भिः कः अर्थः क्रियते? न जहति पदानि स्वार्थं यास्यां वृत्तौ सा अजहत्स्वार्था वृत्ति। प्रेमकान्त अग्रे आगच्छ। तत्र भगिनी अग्रे आगच्छतु। मम शब्दाः तत्र श्रूयन्ते पृष्ठे। अग्रे आगच्छन्तु। पृष्ठे मम शब्दाः श्रूयन्ते। अत्र मनोरमाकारैः किम् उक्तं? भट्टजी त्रिशब्दः स्त्रियां वर्तत एव इति उक्तं खलु। इदं भट्टोजिदीक्षितस्य कथनम् अयुक्तं। कथम् अयुक्तं? यत् प्रियाः त्रयः यस्याः इति अस्ति खलु। प्रियाः त्रयः अस्याः इति लौकिक विग्रहवाक्ये
अजहत् स्वार्थवृत्ति पक्षः इत्यस्य लौकिक विग्रह वाक्ये पदानि यथा स्वार्थं न जहति तद्वत् समासेपि पदानि स्वार्थं न जहति इत्यर्थः। अयमेव अजहत् स्वार्थवृत्ति इत्यस्य अर्थः। हाँ, हाँ। यह एकार्थी भाव यह अर्थ विद्यते स तु अलौकिक विग्रह वाक्यात् एव आगच्छति। तो एकार्थी भाव यह अर्थ अस्ति स तु अलौकिक विग्रह वाक्येपि भवेदेव। एवं अलौकिक विग्रह वाक्ये इत्यस्य अर्थः अलौकिक विग्रह वाक्ये एव समासः भवति। अतः एकार्थी भावः अलौकिक विग्रह वाक्ये एव वर्तते। समासे एकार्थी भावः स्वीक्रियते खलु, तर्हि समासः कुत्र प्रवर्तते? अलौकिक विग्रह वाक्ये। अतः तत्रैव एकार्थी भावरूपं सामर्थ्यम् अस्ति। इदानीम् अजहत् स्वार्थवृत्ति पक्षे त्रिशब्दः लौकिक विग्रह वाक्ये पुंसि वर्तते। एवं खलु। समासानन्तरं दीक्षितैः किमुच्यते? प्रियत्रिशब्दघटक त्रिशब्दः स्त्रियां वर्तत एव उच्यते खलु। तर्हि अजहत् स्वार्थवृत्ति पक्षे त्रिशब्दः स्वार्थं न जहाति। तर्हि त्रिशब्दस्य स्वार्थः कः वर्तते? पुंस्त्वं। तर्हि पुंस्त्वस्य परित्यागः अजहत् स्वार्थायां वृत्तौ न जातम्। पुंस्त्वस्य परित्यागः अजहत् स्वार्थायां वृत्तौ न जातः। तर्हि त्रिशब्दः अजहत् स्वार्थायां वृत्तौ कस्मिन् वर्तते? पुंसि एव वर्तते, न तु स्त्रियां। तर्हि दीक्षितैः अजहत् स्वार्थायां वृत्तौ त्रिशब्दः स्त्रियां वर्तत एव इति यदुक्तं तत् न सम्यक्। एवं खलु। अतः शब्दरत्नकारैः उच्यते अजहत् स्वार्थायां वृत्तिपक्षेपि त्रिशब्दः पुंसि न वर्तते, त्रिशब्दः स्त्रियां न वर्तते, अपितु पुंसि एव वर्तते। एतत् अवगतम्। तदुपरि अजहत् स्वार्थायां वृत्तिपक्षे त्रिशब्दः पुंसि स्त्रियां वर्तत एव इत्यस्य कः अर्थः? यत् समुदायेन स्त्रीरूपः अर्थः उच्यते खलु। प्रियत्रि इति समुदायेन स्त्रीरूपः अर्थः उच्यते। समुदायगतं यदि स्त्रीत्वं वर्तते तद् स्त्रीत्वमेव समास घटक त्रिशब्देनापि उच्यते अजहत् स्वार्थवृत्ति पक्षे। अजहत् स्वार्थवृत्ति पक्षे अन्य पदार्थ प्रतिपादकत्वं त्रिशब्दस्य वर्तते। अतः त्रिशब्देनापि स्त्रीरूपः अर्थः उच्यते एव इति तात्पर्यं यदि स्यात् तदा शब्दरत्नकारैः उच्यते जहत् स्वार्था वृत्तिपक्षेपि तुल्यम्। कुतः? जहत् स्वार्था वृत्तिपक्षेपि अत्र बहुव्रीहि समासः वक्तव्यः खलु। तर्हि जहत् स्वार्था वृत्तिपक्षः भवतु अजहत् स्वार्था वृत्तिपक्षो वा समस्यमान पदयोः अन्य पदार्थ प्रतिपादकत्वं तु अपेक्षते एव। तर्हि अत्र समस्यमान पदं वर्तते प्रिय शब्दः प्रियपदं त्रिपदं च। एवं खलु। तर्हि उभयोः पदयोः जहत् स्वार्था वृत्तिपक्षेपि अन्य पदार्थ प्रतिपादकत्वं स्वीकर्तव्यम्। अन्य पदार्थात्र स्त्रीरूपः अर्थः। तर्हि जहत् स्वार्था वृत्तिपक्षेपि त्रिशब्दस्य स्त्रियर्थ प्रतिपादकत्वं वर्तत एव। तस्मात् जहत् स्वार्था वृत्तिपक्षे च तुल्यता समागता। समागतायां तुल्यतायां जहत् स्वार्था वृत्तिपक्षे तु त्रिशब्दः अनर्थकः इति कथनं भवताम् असंगतं स्यात्। एवं खलु। यदि उच्यते त्रिशब्दः स्त्रियां वर्तते एव इत्यस्य अर्थः स्त्रीत्वनिष्ठ वाच्यता निरूपित वाचकता पर्याप्त्यधिकरणता। स्त्रीत्वनिष्ठ वाच्यता निरूपित वाचकता पर्याप्त्यधिकरणता अयम् अर्थः विवक्षितः। तर्हि स्त्रीत्व समुदायः यदा स्त्रीरूपस्य अर्थस्य वाचकः भवति तदा
समुदायार्थ अर्थात स्त्रीत्वनिष्ठ वाच्यता निरूपित वाचकता पर्याप्त्यधिकरणम समुदायनिष्ठम। पर्याप्त्यधिकरणम इत्यस्य अर्थः पर्याप्ति संबंधेन अधिकरणम। कोऽपि पदार्थः पर्याप्ति संबंधेन समुदाये तिष्ठति, स्वरूप संबंधेन तत् अवयवे तिष्ठति। यथा द्वित्वं, द्वित्वमस्ति खलु, द्वित्वं पर्याप्ति संबंधेन उभयस्मिन् तिष्ठति, अपर्याप्त्या स्वरूप संबंधेन समवाय संबंधेन वा, अर्थात पर्याप्ति भिन्न संबंधेन प्रत्येकं द्वित्वं तिष्ठति। अत्र वाचकता वर्तते खलु, सा वाचकता अन्य पदार्थनिष्ठ वाच्यता निरूपित वाचकता। अन्य पदार्थः कः अस्ति? स्त्री रूपः अर्थः अन्य पदार्थः तन्निष्ठ वाच्यता निरूपित वाचकता समुदाये पर्याप्ति संबंधेन वर्तते, अवयवे स्वरूप संबंधेन वर्तते। अयम् अर्थः विवक्षितः स्त्रियां वर्तत एव इत्यस्य, तदा उच्यते जहत्स्वार्थावृत्ति पक्षेपि तत् स्वीकर्तुं शक्यते। जहत्स्वार्थावृत्ति पक्षेपि प्रियत्रि शब्दस्य स्त्रियर्थवाचकत्वम् अंगीकर्तव्यं खलु, तर्हि स्त्रियर्थनिष्ठ वाच्यता निरूपित वाचकता पर्याप्ति संबंधेन कुत्र अस्ति? समुदाये। स्वरूप संबंधेन कुत्र वर्तते? त्रिशब्दे। तर्हि अजहत्स्वार्थावृत्ति पक्षेपि तुल्यता आगता। तस्मात् जहत्स्वार्थावृत्ति पक्षे त्रिशब्दस्य स्त्रियर्थ प्रतिपादकत्वं नास्ति, अजहत्स्वार्थावृत्ति पक्षे च त्रिशब्दस्य स्त्रियर्थ प्रतिपादकत्वं वर्तते इति वदतां भट्टोजि दीक्षितानां कथनम् असंगतं वर्तते इति शब्दरत्नकाराणाम् आशयः। अतः शब्दरत्नकारैः अयम् आशयः कथम् अभिव्यज्यते? जहत्स्वार्था जहत्स्वार्थयोः जहत्स्वार्था जहत्स्वार्थ रूप पदयोः अर्थ विवरणनेन। जहत्स्वार्था जहत्स्वार्था इत्यनयोः पदयोः कः अर्थः? तर्हि यत्र समास घटक पदार्थ त्यागः तदभावश्च स एव तदा एव जहत्स्वार्था जहत्स्वार्था इति व्यवहारः। अन्त्ये, अन्त्ये इत्युक्ते यदा समास घटक पदानां स्वार्थ परित्यागा भावः वर्तते तदा अजहत्स्वार्था वृत्तिपक्षः। तर्हि स्वार्थ परित्यागा भाव पक्षे त्रिशब्दः प्रियत्रिश घटक त्रिशब्दः कुत्र अस्ति? वृत्तिः न अवबुध्यते। प्रियत्रि अजहत्स्वार्था वृत्तिपक्षे त्रिशब्दस्य स्वार्थ परित्यागः न वर्तते। स्वार्थ परित्यागः इत्यस्य कः अर्थः? स्वार्थ परित्यागः इत्यस्य अलौकिक विग्रह वाक्ये यः अर्थः तस्य यदि परित्यागो भवति तदा स्वार्थ परित्यागः, तदा जहत्स्वार्था वृत्तिः। अलौकिक विग्रह वाक्ये यः अर्थः वर्तते तस्य यदि त्यागः न भवति तदा अजहत्स्वार्था वृत्तिपक्षः। तर्हि प्रियत्रि शब्दे यदि अजहत्स्वार्था वृत्तिपक्षः अंगीक्रियते तदा प्रियाः त्रयः यस्य इति लौकिक विग्रह वाक्ये त्रिशब्दस्य कस्मिन् अर्थे शक्तिः अस्ति? वद वद उच्चैः वद। पुंसि अर्थे शक्ति अथवा पुंस्त्वे